ॐ श्रीकृष्णाय परमात्मने नमः। पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन क्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भवद्वेषिणी। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः। प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृततुके नमः। सर्वोपनिषदो गावः दोक्ता गोपालनन्दनः पार्थो वर्षश्रुति पुत्रा भुक्त्वं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यक्राणवती कृपेण वहनी कर्णेन वेलाकुला। अश्वत्थामविकर्णघोरमहरा दुर्योधनावर्तिनी शोतीर्णा खलु पाण्डवैरणनति कैवर्तः केशवः। पारासर्यवशत्सरोजममलं गीतार्थगण्डोत्कटं नानाज्ञानककेशरं हरिकथा सम्बोधनाबोधितं। लोके सज्जनषद्भवैरहरहः बेबीयमानं मुदा भूयात् भारतपङ्कजं कलिमल प्रत्वंशिन श्रेयसे। मूहं करोति वाचालं बङ्कुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः शृण्वन्ति दिव्यैस्तवैः देवैः साङ्गवदक्रमोपनिषदैः कार्यन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुःसुरासुरगणाः। देवाय तस्मै नमः। देवाय